भक्तामरप्रणतमौलिमणिप्रभाणा मोद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानाम्। यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुतभूतबोधिपटुभिः सुरलोकनाथः स्तोत्र जगत्त्रितय चित्तहररुदारः स्तुष्ये किलाहमपि तं प्रथमं जिनेन्द्रम्। बोध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम्। बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सह साग्रहीतुम्। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमः सुरगुरु प्रतिमोऽपि बोध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरितुमलमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः। प्रत्यात्मवीरमविचारमृगो मृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्माम्। यत्कोकिलः किल मधौ मधुरं विरोति तच्चामृचारुकलिकानिकरैकहेतु त्वत्संस्तवेन भवसन्तति सन्निबद्धा पापं क्षणक्षयमुपैति शरीरबाजाम्। आक्रान्तलोकमलिनीलमशेषमाशु सूर्याशु भिन्नमिव शार्वरमन्धकारम्। मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति सतां नलिनीन्दलेषु मुक्ताफलद्युतिमुपैति ननुदबिन्दुः। आस्तां तव स्तवनमस्तु समस्तदोषम् त्वत्संकथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकाशभाञ्जी। नात्यद्भुतं भुवनभूषणभूतनाथ। भूतैर्गुणैर्भुवि भवन्तमभिष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा। भूत्याश्रितं यैह नात्मसमं करोति। दृष्ट्वा भवन्तमनिमेषविलोकनीयम् नान्यत्र तोषमुपयाति जनस्य चक्षुः। पीत्वा पयः शशिकरः द्युति दुग्धसिन्धोः। क्षारं जलं जलनिधेरसितुं क इच्छेत्। यः शान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत। तावन्त एव खलु तेऽप्यणवः पृथिव्याम् यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्व ते सुरनरोरघनेत्रहारी निःशेषनिर्जितजगत्त्रयोपमानम्। बिम्बं कलङ्कमलिनं कनिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति। ये संश्रितासि जगदीश्वरनाथमेकम् कस्तान्यवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर् नीतं मनागपि मनो न विकारमार्गम्। कल्पान्तकालमरुताचलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानाम् दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाभोधरोदरनिरुद्धमहाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकाराम् गम्यं न राहुवदनस्य न वारिदानां विभ्राजते तव मुखाब्जमनल्पकान्ति। विद्योतय जगदपूर्वशशाङ्कबिम्बम् किं शर्वरीषु शशिनान्विवस्वता वा। युष्मन्मुखेन्दुदलितेषु तमसु नाथ निष्पन्नशालिवनशालिनि जीवलोके। कार्य किय जलधरार जलभारं नम्रः। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु। तेजः स्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। मन्ये वरं हरिहरादय एव दृष्ट्या दृश्येषु येषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं त्वदुपमं जननी प्रसूता। सर्वा दिशो दधति भानि सहस्ररश्मिम् प्राच्येव दिग्जनयति स्फुरदंशुजालम्। त्वामामनन्ति मुनयः परमं पुमांस मादित्यवर्णममलं तमसः परस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युम् नान्यः शिवः शिवपदस्य मुनीन्द्र पन्थः। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात्। धातासि धीरशिवमार्गविधिर्विधानाद् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ। तुभ्यं नमः क्षितितलामलभूषणाय। तुभ्यं नमस्त्रिजगतः परमेश्वराय। तुभ्यं नमो जिनभवोदधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषः त्वं सञ्चितो निरवकाशतया मुनीश। दोषैरुपात्तविविधाश्रयजातगर्वः स्वप्नान्तरेऽपि न कदाचिदपेक्षितोऽसि। उच्चैरशोकतरुसञ्चितमुन्मयूख मा भाति रूपममलं भवतो नितान्तम् स्पश्चोल्लसत्किरणमस्ततमो वितानम्। बिम्बं रवेरिव पयोधरपार्श्ववर्ती सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुः कनकावदातम्। बिम्बं वियदविलसदंशुलतावितानम् तुङ्गोदयाद्रिशिरसीव सहस्ररश्मिः कुन्दावदात चलचामरचारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम् उद्यक्षशाङ्कशुचिनिर्झरवारिधार मुच्चहस्तटं सुरगिरैरिव शातकम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चः स्थितं स्थगितभानुकरप्रतापम् मुक्ताफलप्रकरजालविवृद्धक्षोभम् प्रख्यापय त्रिजगतः परमेश्वरत्वम् गम्भीरताररवपूरितदिग्विभागस् त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः सद्धर्मराजजयघोषणघोषकः सन् खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी मन्दारसुन्दरनमेरुसुपारिजात सन्तानकादिकुसुमोत्करवृष्टिरुद्धा गन्धोदबिन्दुशुभमन्दमरुतप्रपाता दिव्यादिवः पतति ते वचसां ततिर्वा शुम्भत प्रभावलय भूरिविभाविभुस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्याजयत्यपि निशामपि सोमसौम्याम् स्वर्गापवर्गगममार्गविमार्गणेश्चः सद्धर्मतत्त्वकथनाकपटुस्त्रिलोक्यः दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणः प्रयोज्यः उन्निद्रहेम नवपङ्कजपुञ्जकान्ति परयुल्लसन्नखमयूखशिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रधत्तः पद्मान् तत्र विबुधाः परिकल्पयन्ति। इत्थं यथा तव विभूतिरभूजिनेन्द्र धर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभादिनकृतः प्रहतान्धकारा तादृक्कुतो ग्रहगणस्य विकाशिनोऽपि श्च्योतन्मदाविलविलोलकपोलमूल मत्तभ्रमदभ्रमरनादविवृद्धकोपम् ऐरावताभमिभमुद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानाम् भिन्नेभकुम्भगलदुज्ज्वलशोणिताक्त मुक्ताफलप्रकरभूषितभूमिभागः। बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसञ्चितं ते। कल्पान्तकालपवनोद्धत वह्निकल्पम् दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गम् विश्वं जिघत्सुमिव सम्मुखमापतन्तम् त्वन्नाम कीर्तनजलं शमयत्यशेषम् रक्ते क्षणं समदकोकिलकण्ठनीलम् क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेन निरस्तशङ्कः त्वन्नामनागदमने हृदयस्य पुंसः। वल्गतुरङ्गगजगरजितभीमनाद माजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धम् त्वत्कीर्तनात्तम इवाशुभिदामुपैति। कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुर्योध भीमे युद्धे जयं विजितदुर्जय जय पक्षः त्वत्पादपङ्कजवनाश्रयिणो लभन्ते। आम्भोनिधौ क्षुभितभीषणनक्रचक्र पाठीनपीठभयदोल्बणवाडवाग्नौ रङ्गतरङ्गशिखरस्थितयानपात्रः त्रासं विहाय भवतः स्मरणाद् व्रजन्ति। उद्भूतभीषणजलोदरभारभुग्नः शोच्यां दशामुपगताश्च्युतजीविताशः त्वत्पादपङ्कजरयोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपाः। आपादकण्ठमुरुशृङ्खलविश्चिताङ्गा गाढं बृहन्निगडकोटिनिघृश्च जङ्घः त्वन्नाममन्त्रमनिशं मनुजा स्मरन्तः सन्ध्यः स्वयं विगतबन्धभया भवन्ति। मत्तद्विपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिधिमहोदरबन्धनोत्थम् तस्याशु नाशमुपयाति भयं भियेव यस्तावकं स्तवमिमं मतिमानधीते। स्तोत्रस्रजं तव जिनेन्द्रगुणनिबद्धां भक्त्या मया रुचिरवर्णविचित्रपुष्पां धत्ते जनो यैह कण्ठगतामजस्त्रम् तं मानुतुङ्गमवशासमुपैति लक्ष्मीः तं मानुतुङ्गमवशासमुपैति लक्ष्मीः। बोलो आदिनाथ भगवान की, बोलो आचार्य मानतुंग स्वामी जी की, बोलो आज के आनंद की।